नमो नमः। अहमस्मि डॉक्टर सुनीता थत्ते। अद्य प्रभृति अस्माकं निःशुल्क संस्कृतानुवादकक्षायाः आभासीपटले आयोजितस्य कार्यक्रमस्य वयं बहव्यः उत्तमाः प्रस्तुतयः रेकार्डिंग् पार्ट् 1, 2, 3 इति मध्ये दृष्टवन्तः। आगच्छन्तु आयोजनस्य अवशिष्टाः प्रस्तुतयः द्रक्ष्यामः। तथैव अस्माकं समूहे याः गीताव्रतिन्यः भगिन्यः सन्ति तासाम् अभिनन्दनम् अपि कुर्मः। तदर्थम् अहं सूत्रसञ्चालकं मुकेश महोदयं निवेदयामि यत् कार्यक्रमम् अग्रे नयतु। नमो नमः सर्वेभ्यः। अद्यतनीयायां कक्षायाम् अहं सर्वेषां स्वागतं करोमि। वयम् अस्य कार्यक्रमस्य अद्यतनीयस्य आरम्भं कुर्मः। तदर्थम् अहं सरस्वतीवन्दनां करोमि। सर्वेपि सिद्धाः भवन्तु। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। नमो नमः। अहं सर्वेषां स्वागतं कृत्वा अद्यतनीयं कार्यक्रमम् अग्रे नेतुं सर्वप्रथमम् आह्वयामि। स्वागतगीतार्थं श्रीमतीं भावना मुंडे महोदयां यत् सा स्वागतगीतं प्रस्तूयेत्। नमो नमः। नमस्कार। वंदे संस्कृत मातरम्। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरोर्गीर्वाणभाषाया त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी बेला वयं भाषानुरागिजनाः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। नमो नमः। धन्यवादाः। वयं सर्वेपि अस्माकम् अतिथिमहोदयानां महनीयानां भूयः भूयः स्वागतं कुर्मः वन्दामहे। इदानीम् अहम् अनुभवश्रावणार्थं तथा च अस्माकं रविवासरस्य कार्यक्रमस्य चित्रणं प्रस्तोतुं महोदयां निवेदयामि डॉक्टर माणिक अकोलिकर महोदयां यत् सा स्वप्रस्तुतिं दद्यात्। नमो नमः। गत रविवासरस्य 22 जून दिनाङ्कस्य कार्यक्रमः अतिसुन्दरः गरिमामय च आसीत्। एषः सर्वः डॉक्टर सुनीता भगिन्याः तपस्यायाः परिणामः अस्ति। भवत्याः समर्पणं, निष्ठा, सहृदयता च अनुकरणीयाः सन्ति। भवत्याः अध्यापनशैली अतीव प्रभाविनी, सरला च अस्ति। भवत्याः कारणात् एव संस्कृत भाषायां प्रति मम रुचिः सज्जाता। अधुना भवत्याः सुन्दरः कार्यक्रमः
सञ्चालितः सः अतीव प्रसन्नस्य। अस्मिन् शुभकार्यक्रमे डॉक्टर घनश्यामजी दीक्षित महोदयस्य उपस्थितिः अस्माकं कृते गौरवस्य विषयः आसीत्। तस्मै अपि वयं धन्यवादं ज्ञापयामः। सर्वेषां सहयोगेनैव एषः कार्यक्रमः सफलः जातः। अहं सुनीता भगिन्याः स्वास्थ्यं सुखं दीर्घायुष्यं च कामये। जयतु संस्कृतं, जयतु भारतम्। बहु जयतु शोभनं, संस्कृतम्। धन्यवादः। अहम् अत्र वक्तुम् इच्छामि यत् एतत् सर्वं माणिक् महोदया स्वयमेव लिखितवती। स्वयमेव प्रथमं बहु तु शोभनम्। हिन्दी भाषायां लिखितवती, अनन्तरं तस्य अनुवादं कृत्वा प्रेषितवती मह्यं। तर्हि त्रुटयः न आसन् अधिका। अग्रे मुकेशजी, चलतु। तव सञ्चालनं बहु शोभनम् अस्ति। बहु शोभनं, तदेव अहं वक्तुम् धन्यवादाः। इच्छामि बहुत यत् बहुत अच्छा, कार्यक्रम मतलब संचालन बहुत ही बढ़िया किया पिछली बार भी और अभी। बहुत बढ़िया, मतलब कार्यक्रम में 4 हाँ, चांद तो इनके संचालन 4 से चांद भी लग लगा, रहे सच बात है। हैं। और न न संस्कृत न तो न इतना हाँ, बढ़िया, मतलब इतना व्यवस्थित बढ़िया बोलते हैं। अग्रे धन्यवादाः। चलतु मुकेश जी। आम्, इदानीम् अहम् अग्रे कार्यक्रमं नेतुम् अस्माकं मध्ये केचन तादृशाः संस्कृताध्येतारः सन्ति ये न केवलं संस्कृतं पठन्ति, न केवलम् अत्र कक्षायां संस्कृताध्ययनं कुर्वन्ति, तत्परं ते इतोपि संस्कृतग्रन्थान् यत् सर्वेषां वास्तविकं ध्येयमस्ति तेषां ग्रन्थानाम् अपि पारायणं कुर्वन्ति, तेषां स्मरणमपि कुर्वन्ति। तदर्थम् अत्र अस्माकं मध्ये केचन गीताव्रति अध्येतारः सन्ति। तेषाम् अभिनन्दनार्थम् अहं माननीयां डॉक्टर थत्ते महोदयां निवेदयामि यत् सा सर्वेषाम् अस्माकं गीतावृत्ति अध्येतॄणाम् अभिनन्दनं कुर्यादिति। अत्यन्त हर्षस्य विषयः यत् अस्माकं मध्ये याः भगिन्यः अध्येतृरूपेण अत्र संस्कृतस्य अनुवादकक्षायां प्रतिरविवासरम् उपस्थिताः भवन्ति, तासु बहव्यः गीतायाः कण्ठस्थीकरणं कृत्वा श्रीमद्भगवद्गीतायाः न केवलम् एकम् अध्यायम् अपि तु 18 अध्यायानां कण्ठस्थीकरणं कृत्वा गीतावृत्ति इति पदवीं प्राप्तवत्यः। तर्हि तासां प्रति अस्माकं कक्षायाः पक्षतः अभिनन्दनम्, अभिवादनं, वन्दनं। सर्वप्रथमा अस्ति गीतावृत्ति श्रीमती प्रतिभा देवले भगिनी, गीतावृत्ति श्रीमती सुखदा जावडेकर भगिनी, गीतावृत्ति श्रीमती मीनाक्षी किंगे महोदया, गीतावृत्ति श्रीमती स्नेहा भाटवडेकर महोदया। अस्याः विषये वक्तुम् इच्छामि यदेषा श्रीमच्छङ्कराचार्यस्य शृङ्गेरी मठस्य परीक्षायां 100% अंकान् प्राप्य सर्वोत्तमं स्थानं प्राप्तवती, सुवर्णपदकमपि प्राप्तवती। एतस्याः अपि अभिनन्दनम्। अनन्तरं श्रीमती रूपाली गिरी महोदया, एषा अपि गीतावृत्ति अस्ति। श्रीमद्भगवद्गीतायाः 18 अध्यायानां कण्ठस्थीकरणं सरलं नास्ति। तर्हि वयं सर्वे अस्माकं संस्कृतानुवादकक्षापक्षतः सर्वासाम् अपि गीतावृत्ति भगिनीनाम् अभिनन्दनं कुर्मः, अभिवादनं कुर्मः, वन्दनं च कुर्मः। एकवारं करतलवादनेन एतासाम् अभिनन्दनम्। इदानीं समयोऽस्ति अस्माकं मुख्यातिथिमहोदयानाम् उद्बोधनस्य, व्याख्यानस्य च। तथापि अहम् एकामेकां भगिनीम् आमन्त्रयामि यत् कृपया एकमेकं श्लोकं गीतायाः श्रावयन्तु। सुखदा जावडेकर भगिनी। शरीरे यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति
वायुर्गन्धा निवाशयात्। ये श्लोक बहु शोभनम्। अध्याय 15। हाँ, ये श्लोक अध्याय 15 में का है। और इसे ये मुझे बहुत पसंद है, क्योंकि जीवात्मा जो है, वो जीवात्मा जिस तरह वायु अपने साथ जिस जिस वस्तु का सुगंध यानी वास, मराठी में बोलते वास, अपने साथ लेके जाता है, वैसा ही जीवात्मा ही एक शरीर का त्याग करके दूसरे शरीर में अपने इंद्रिय के साथ, अपने मन के साथ दूसरे शरीर में प्रवेश करता है। इसलिए भगवान कहते हैं कि तुम अपने वासना पर नियंत्रण करो, इच्छा पर नियंत्रण करो, और जैसे है वैसे ही स्थिति में, समस्थिति में रहने का प्रयत्न करो। बहु शोभनं ताई, बहु शोभनम्। इदानीम् अहम् आमन्त्रयामि मीनाक्षी किङ्गे भगिनी। नमो नमः। अत्र स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्यास्तांस्तितिक्षस्व भारत। ये श्लोक दूसरे अध्याय में है, और ये श्लोक मुझे इसलिए पसंद है क्योंकि इसमें भगवान ने अर्जुन को बताया है कि कौन सा भी कितना भी कठिन परिस्थिति आए तो भी डट के मतलब सामना करना चाहिए, सहनशीलता उसमें आनी चाहिए। समस्त सब भोगों को अनित्य बतलाया इस श्लोक ने, और सुख दुख द्वंद्व ये तो सहन करने की आज्ञा दी है इस श्लोक में। भगवान कहते हैं कि कुंती पुत्र, सर्दी गर्मी और सुख दुख देने वाले इंद्रिय जो है और उसके विषय के संयोग उत्पत्ति विनाशील है, आते हैं जाते हैं, लेकिन तुझे उस डट कर सामना करना चाहिए। वैसे ही हम लोग अपने जीवन में सब मतलब कौन सी भी कठिन परिस्थिति आए तो उसको सामना करना चाहिए, सहनशीलता हमें आनी चाहिए। बहु शोभनं, बहु शोभनं मीनाक्षी ताई। इदानीम् अहम् आमन्त्रयामि प्रतिभा देवळे भगिनीं, कृपया आगच्छतु, श्लोकमेकं च श्रावयतु। सर्वेभ्यः नमो नमः। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम्। श्रीमद् भगवद गीता में 9वें अध्याय में 22 नंबर का ये श्लोक है। तो ये श्लोक मुझे बहुत पसंद है क्योंकि भगवान कहते हैं अगर आप अनन्य भाव से सिर्फ मुझे ही बचते हैं, सिर्फ मेरा ही चिंतन करते हैं और हर एक काम में अगर आप मेरा स्मरण रखते हैं तो आपका जो कुछ योगक्षेम है वो मैं चलाता हूँ और मैं उसका भार वहाने में सक्षम हूँ, ऐसा भगवान कहते हैं। तो भगवान का सतत चिंतन करना ये बहुत ही आवश्यक बात है, इसीलिए मुझे ये श्लोक बहुत पसंद है। धन्यवाद। बहु शोभनं प्रतिभाजी। इदानीम् अहम् आमन्त्रयामि डॉक्टर रूपाली गिरि भगिनीं, यत् कृपया आगच्छतु, रुचिकरं श्लोकं च श्रावयतु। सर्वेभ्यो नमो नमः। उत्थरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैवैयात्मनो बन्धुरात्मैव रिपुरात्मनः। अहम् अस्य श्लोकस्य निम्नार्थं दातुं न इच्छामि, किन्तु अस्य वर्गस्य अभिप्राय दातुम् इच्छामि। स्वागतं, वदतु। आचार्य, भवत्या झूम माध्यमेन तत्र संस्कृत शिक्षणम् अतीव आकर्षकं च आसीत्। गंभीरा स्पष्टा च पठनशैली विद्यार्थिनां मनसि संस्कृत भाषाया सौन्दर्यं स्पष्टं प्रकाशितवती। बहु शोभना वाक्यरचना। हाँ। प्रत्येकस्य छात्रस्य सक्रियसहभागितां सुनिश्चित्य संवादात्मकं शिक्षणम् अतीव सराहनीयम्। सर्वेषां जिज्ञासानां धैर्येण समाधानं प्रदातुं भवत्याः समर्पणं भाव प्रशंसनीयः। भवत्याः अध्यापनं न केवलं ज्ञानदायी अपितु प्रेरणादायकमपि आसीत्।
धन्यवादः। बहु शोभनं रूपाली जी, भवती बहु शोभनं संस्कृतं लिखितवती, पठितवती अपि। यतोहि अहं न जानामि स्म यत् भवती अभिप्रायमपि श्रावयिष्यसि। बहु शोभनम्। इदानीम् अहम् आमन्त्रयामि श्रीमती स्नेहा भाट्टवडेकर महोदयां, यत् सापि आगच्छतु, श्लोकमेकं श्रावयतु गीतायाः। अहं गीतायाः विषये एतत् चिन्तयामि यत् अस्माकं ये मुख्यातिथि महोदयाः सन्ति तेषां PhD इत्यस्य विषयः गीताम् आश्रित्य एव आसीत्। अत एव अहं चिन्तितवती यत् एतासां परिचयः अपि आवश्यकः अस्माकं कक्षायां, तथैव कण्ठस्थीकरणं नास्ति सरलम्, अत एव एतासां अभिनन्दनम् अपि आवश्यकं। तर्हि अहं अभिनन्दनं करोमि सर्वासाम् अपि भगिनीनां। स्नेहा भाट्टवडेकर भगिनीं च आमन्त्रयामि। नमो नमः दीदी। नमो नमो नमः नमः। सर्वेभ्यः। हाँ, मैं 11वां जो भगवद गीता का अध्याय है उसमें से 46 जो श्लोक है वो मुझे अच्छा लगता है। किरीटिनं गदिनये चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। जो अनुसंधान हम रखते हैं वो सगुण रूप का रखते हैं, इसलिए भगवान अर्जुन को विश्व रूप दर्शन दिखाया, फिर भी उसके मन में भगवंत का जो चतुर्भुज रूप है वो ही उसकी इच्छा करता है। जो मुकुट है भगवान के सर पर, उसके हाथ में जो गदा है, चक्र है, तो वो रूप ही वो उसे उसमें ही वो उसको देखना चाहता है। और वो हमारे भी हृदय में हमेशा है। ये मुझे ये श्लोक बहुत अच्छा है। धन्यवादः। बहु शोभनं स्नेहाजी, भवतीनां विशेषम् अभिनन्दनं, यतोहि 100% अङ्कान् प्राप्य एषा सुवर्णपदकं प्राप्तवती। इदानीं भवन्तः सर्वे मुकेश महोदयस्य प्रशंसां कृतवन्तः। अहं वक्तुमिच्छामि यत् मम सौभाग्यं यत् मुकेशः छात्ररूपेण शिष्यरूपेण मह्यं प्राप्तः। एषः अतिप्रतिभाशाली छात्रः अस्ति, इदानीं तु शिक्षकः अस्ति। एषः कविताम् अपि रचयति, न केवलं हिंदी भाषायाम् अपि संस्कृत भाषायाम् अपि रचयति। अहं मुकेश ओझा महोदयम् आमन्त्रयामि यत् यत्किमपि तेन रचितं तत् अत्र श्रावयतु। धन्यवादाः महोदयाः। सर्वप्रथमं तु अहं कथयितुं महोदयया प्राप्तः तत् महोदयायाः सौभाग्यम् इति तु सा कथयति, परन्तु महदिदं मेपि सौभाग्यमस्ति यत् मया महोदया प्राप्ता, तथा च अहं महोदयायाः संस्कृतं पठितवान्, ज्ञातवान् च। तथा च संस्कृतं तु अद्भुतमेव अस्ति, सर्वे जानन्त्येव। एतत् संस्कृतं यदा मम जीवने आगतं, सम्पूर्णमपि जीवनं परिवर्तितं मे। तर्हि अहम् अत्र भवतां सर्वेषां पुरतः महोदयायाः धन्यवादान् ज्ञापयामि। धन्यवादाः पुनः। इदानीम् अहम् एकां त्रिश्लोकीं गुरुवन्दनां श्रावयामि। अहं प्रथमतया यदा हिंदी भाषया एकां कवितां लिखितवान् आसम्, सा कविता गुरोः निमित्तमेव आसीत्। अहं महोदयायै समर्पितवान् आसम् तां कविताम्। इदानीमपि अहं प्रथमतया यदा संस्कृते मया रचना कृता अनुष्टुप् छन्दसि, अनुष्टुप् छन्दः अस्माकं संस्कृते भवति, सरलः छन्दः। गीता तु अनुष्टुप् छन्दसि अस्ति, इतोपि छन्दांसि सन्ति तत्र, परन्तु अनुष्टुप् छन्दः सरलं। तदर्थम् अहं त्रिश्लोकीम् एकां गुरुवन्दनां लिखितवान् अस्मि, तदहं श्रावयामि। ॐ श्री गुरुभ्यो नमः। जगदाधारभूतः सन् ज्ञानं यच्छति भूतले, पुण्यस्नेहेन यो युक्तः तं गुरुं प्रणमाम्यहम्।
यो नेता सर्वलोकानां विश्वन्नयति मुक्तये मोक्षं तु यस्य क्रोडे वै तं गुरुं प्रणमाम्यहम्। ब्रह्मेति ज्ञायते यो हि शिवविष्णुप्रमाणतः परब्रह्मेति यश्चापि तं गुरुं प्रणमाम्यहम्। तं गुरुं प्रणमाम्यहम्। तं गुरुं प्रणमाम्यहम्। श्री गुरुभ्यो नमः। नमो नमः। बहु शोभनम मुकेश जी। अत्यंत अस्खलिता सारगर्भिता कविता श्लोक रूपेण भवता रचिता। एका अपि त्रुटि नास्ति छंद विषये मात्राणामपि। तदर्थं भवान् अत्यंत श्लाघ्यः प्रशंसनीयः। धन्यवादः। इदानीं कस्य समयः? इदानीं महोदयस्य व्याख्यानस्य एव समयः अस्ति न? आम् आम्। किमपि अवशिष्टं न? न इदानीं तु अवशिष्टं नास्ति महोदयानाम् महोदयानामेव। हा, इदानीम् अस्माकं एषा मीट् अपि समाप्तप्राया अस्ति। अतः वयं डॉक्टर घनश्याम दीक्षित इत्येतेषां व्याख्यानम् अग्रिम ज़ूम् मीट् मध्ये, इत्युक्ते रेकॉर्डिंग पार्ट 5 इति मध्ये श्रोष्यामः द्रक्ष्यामश्च। तदा प्रभृति नमस्कारः, धन्यवादः, नमो नमः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारत।